दक्षादः करपल्लवेलसदसिं दक्षोध्वगे शूलिनीं व्यामोर्ध्वे फलकोज्ज्वलां कटितटन् अस्तान्यहस्ताम्बुजं शूलग्राहतकासरासुरशिरो निष्टं प्रवृष्टं सुरैः जुष्टामिष्टफलप्रदां भगवतीं मुक्तिस्थलस्थां भजे। यत्संवाहनलोभिनः शशिकलाचूडस्य हस्ताम्बुजस्पर्शेनापि च लोहितायति मुहुस्त्वत्पादपङ्केरुहं तेनैवोधरकासरासुरशिरःशृङ्गाग्रसंचूर्णना प्राचण्ड्यं तदनुष्ठितं किल कथं मुक्तिस्थलस्थे शिवे। त्वत्पादं निजमस्तके घटयितुं लोकेन के जनाः किं नारचयन्ति दुश्चरतपः चर्यासपर्यादिकं मन्ये धन्यतमं तु देवि महिषं वैरस्थयैव त्वया यन्मूर्ध्नि स्वयमेव पातकहरं पादाम्बुजं पातितं त्वत्पादाम्बुजमर्पितं क्व नु शिवे किन्नु त्रयीमस्तके नित्यं तत्त्वविचारदत्तमनसां चिन्ताम्बुजग्रेषु वा किं वा त्वत्प्रणयप्रकोपविनमन् मारारिमौलिस्थले किं प्रोत्कण्ठितघोरसैरिभमः दैत्येन्द्रमूर्धान्तरे त्वत्पादाञ्चलरूपकल्पलतिका भालप्रवालद्वयम् एतावत् कलयन्ति जातु शिरसा नम्रेण कम्रोज्ज्वलं तेषामेव हि देवि नन्दनवनक्रीडासु लभ्यं पदं स्वर्वल्लीतरुणप्रवालभरणं सेवानुरूपं फलं धावल्यं परिलाल्यते पुररिपोः अङ्गेन तुङ्गश्रिया किञ्च श्यामलिमापि कोमलतरे भात्येव गात्रे हरेः तत्तादृक्पदवीं ममापि जनयत् अस्तोकसेवारसात् आरुण्यं तव लीयते चरणयोः कारुण्यमूर्ते शिवे आरुण्यं तदिदं त्वदीयपदयोः आभाते तत्केचन प्राहुस्तुङ्घनितम्भभारभरणा क्लान्त्या किलोपागतम् अन्ये माहिषमूर्धपेशमिलितं रक्तद्रवं मन्वते मन्येऽहं तु न तेषु सान्द्रमनुरागा उद्गारमेवानयोः प्राहुः पद्मसमाश्रयं शतधृतिं त्वत्पादपद्माश्रयात् अन्तस्त्वत्पदपद्मवीक्षणवशात् कृष्णोऽपि पद्मे क्षणः यत्पादार्चनमामनन्ति सुधियो दारिद्र्यविद्रावणं मुक्तिक्षेत्रगते भवानि तदपि त्वत्पादपद्मार्चनं पादं ते सहसीरुहाद्रुहमिमं यत्सेवते पद्मभूः नूनं तत्स्वनिवासपङ्कजवरश्रीलङ्घनाशङ्कया गोविन्दोऽपि च वारिराशिदुहितुर्वासाब्जबाधाभिया स्वस्यैवाग्रकरोद्गृहीतकमलत्राणाभिलाषेण वा सेवन्ते कलसम्पदे सुखमयाः शीतांशवस्त्वत्पदं त्वत्पाको ननु वीक्ष्यते हि नितराम् अन्येषु शीतांशुषु एको बालक एव मौलिमयिते यातो ललाटात्मताम् अन्यो निर्मलगण्डमण्डलदशाम् अन्यौ तु धन्यौ गतौ घोरं पादसहस्रकं प्रकटयन् नाशाशुभासां पतिः ध्वान्तं नो पुनरान्तरं शमयितुं शक्नोति शैलात्मजे तत्पादद्वितयेन कोमलतरेणानेन चेतस्पृशा जन्तूनां बहिरन्तरन्थतमसं कृन्तन्त्यनन्तं शिवे
सूर्येन्द्वग्निसमेरणादिसकलस्वर्वासिनामुन्मदः सर्वाण्येव पदानि यो मदितवान् दुर्वारशौर्योष्मणा तं घोरं महिषासुरं निजपदे नैकेन संरुध्नति यत्त्वं प्रत्यक्रुधास्ततः किमपरं त्वद्वैभवं ब्रूमहे एकं वामतयैव दक्षिणतयैव अन्यत्पदं देहिनां ख्यातं मुक्तिपुराधिवासिनि शिवे चित्रं त्वयि त्वीदृशम् आनम्रेषु जनेषु भीष्टकरणे पादावुभौ दक्षिणौ आनम्रे तु कृतागसि स्मरहरे वामाक्षि वामावुभौ आनम्रस्य पुरद्रुहः शिरसि ते पादाब्जपातः शिवे जीयाद्येन बभूव पङ्कजवती मौलिस्रवन्ति क्षणं किञ्चोदञ्चितबालपल्लववती जाता जटावल्लरी लाक्षापातवशेन सान्ध्यशुषमा सान्द्रा च चान्द्रीकला दृष्ट्वा रात्रिषु चन्द्रपादजनितां पाथोरुहाणां व्यथां देवी त्वं करुणाकुलेव कुरुषे तद्वैरनिर्यातनं मानानम्रमहेशमौलिवलभी वासस्य शीतत्विषो नित्यं पङ्कजपादघातजनिता बाधा यदा धीयते सम्भ्रान्तिस्तव देवि सा विजयते मानावनम्रे शिवे त्वत्पादाम्बुरः प्रहारमुदिते मन्दं समुत्थायिनी लाक्षारागरसारुणं निपतितं गङ्गापयश्रीकरं दृष्ट्वा शोणितशङ्खया तरलिता कान्तं यदा लम्भथाः सा पादद्वितया हतिर्जयति ते यस्यां गिरीन्द्रात्मजे प्राचीनेन्दुयुतेन केन्दुदशके मौलिस्थली सङ्गते स्वस्यैकादशमूर्तिता समुचितान् एकादशैवोडुपान् आबिभ्राण इव बभौ स भगवान् एकोऽपि रुद्रस्वयं किं वैरिञ्च करोटिकोटिनिहतं किं वा फणिग्रामणि निःश्वासानिलखेदितं विदमिति प्रेमाद्रसल्लापिना मानस्योपशमे करेण शनकैः आमृद्नथा शम्भुना भूयश्चुम्बितम् अम्बुजद्युतिपदं ध्यायामि माये तव पूर्वं जह्नुसुता सुकृन्मुररिपोः श्रीपादसङ्क्षालना पुण्यादिदृशवैभवा समभवत् गोविन्द वन्द्ये शिवे सेयं सम्प्रति शम्भुमौलिनिलया मानप्रसङ्घानतौ नित्यं त्वच्चरणावसेचन भुवा पुण्येन कीदृग्भवेत् पूर्वं व्याकरणप्रपञ्चनविधौ लब्ध्वाप्यनेकं पदं किं नो तृप्तिमगाधगाधिपसुते शेषः फणिग्रामणिः आलीनः शशिमौलिमूर्धनि चिरं प्रेमप्रकोपानतौ लब्धुं ते पदमेकमेव कुतुकी नित्यं यतो वर्तते तिष्ठन्त्यां प्रणयप्रकोपवशतो बाष्पाकुलक्ष्यां त्वयि श्रीकण्ठेन खदर्पणप्रतिफलद्रूपे पुरोवर्तिनि पादाग्रे पतितोऽयमित्यभिहिते सख्या तवालोकनं लोलं पादतले विभाति सहसा सा कोपमालीमुखे कान्तालोकनलज्जया विनमिते कान्ते मुखाम्भोरुहे यासौ भूतलपातुकानयनयोः शोभा तवा भासते सा तावत्तरुणारुणाम्बुजयुगभ्रान्त्या त्वदङ्घ्रिद्वया प्रान्ते भाति मरन्दपानकुतुका भ्रान्तेव भृङ्गावली किं ब्रूमः कुटिलात्मकोऽपि कबरी भारस्त्वदीयः शिवे
केलिविश्लथितस्तनोति यदयं त्वत्पादसंस्पर्शनं तद्भूयस्व मनोगणादृतगुणः त्वन्मौलिसंलाल्यतां धत्ते चित्रमसौ त्वदङ्घ्रिभजनात् किं केन नो लभ्यते। रागद्वेषमुखा हि विभ्रमभरा नश्यन्ति विश्वेश्वरी त्वत्सङ्गादिति मुक्तिदेशनिलये मिथ्याजनैः कथ्यते। उद्यद्वेषमुदारविभ्रमभरं गात्रं ददत्या त्वया रागोऽपि धृतयेधिकं चरणयोः शोणाम्भुजच्चाययोः देवी त्वत्पदसत्परागमनिशं मौलौ समाभिभ्रतां साधूनामपरागतैव भवतीत् आश्चर्यमास्तामिदम्। पादस्तेन खरप्रभावलसितो जागर्ति सोऽयं पुनः चित्रं नाम खरप्रभावलसितो दुष्टासुरं पिष्टवान्। द्वित्वेन स्थितयोस्त्वदीयपदयोः द्वैतं निरस्य स्फुटं कैवल्यप्रतिपादने कुशलता जातेति कोऽयं क्रमः किं वा युक्तिभिरत्र मुक्तिकरता व्यक्तैव ते पादयोः मुक्ता एव हि विस्फुरन्ति विमलाः त्वत्सङ्गिनो मीनकाः। पादाग्रं तव कामदं सुरलता शाखाग्रमाचक्ष्महे जाता यत्र हि बालपल्लवरुचिः स्वैरेव रागोदयैः उत्सर्पन्नखमण्डली सुषमया पुष्पालिरुत्पादिता सञ्जातालिरुतिश्च मञ्जुलतरैः मञ्जीरसिञ्जारवैः देवीयं तव सन्नतेशमकुटस्वर्लोककल्लोलिनी कल्लोलाहतिभिर्विशेषविमला जीयान्नखश्रेणिका यद्धावल्यमवाप्तुमाथ कुतुकाः तोये तपस्त्यन्त्यमी धीनः फेणकणाश्च मौक्तिकगणाः शङ्खाश्च शङ्कामहे माने शम्भुशिरः प्रहारचरितं नैव त्वदिच्छाकृतं जाने देवि पदाब्जयोस्तु पुरजिन् मूर्ध्ना विरोधादिदं ये ते पादनखांशुबद्धकलहाः शीतांशुमन्दाकिनी भोगीन्द्रः किल शङ्करस्य शिरसा शङ्खां विना रक्षिताः देवी त्वच्चरणोज्ज्वलन्नखगृणी श्रेणीषु लीनो नमन् आभाति स्फटिकाचलस्फुटतटी शायीव सायन्नटः हंसालीनवपुस्वयं कमलभूः क्षीराब्धिशायीव च श्रीभर्ता मघवापिनाकसरसि स्नायन्निवालोक्ष्यते डोलाकेलिविधो हिमाचलशिला देशे समभ्याहतात् पादाग्रातवयानि यावकरसा प्रस्यन्दनान्याम्बिके तान्याभ्यागतशुम्भुसङ्गरभवत् रक्ताम्बुविस्तारणा बन्धुक्षेपनिभानि नन्दनमरी वन्द्यानि वन्दामहे डोलाकेलिषु यं हिमाचलशिला लग्नं वने वासिनो भक्त्या योगिवरास्त्रिपुण्ड्रकलिते लिम्पन्ति फालान्तरे यं सिद्धप्रमथाः समेत्य तिलकं कुर्वन्ति नत्वा मुहुः तं दाक्षायणि ते कदानुपदयोः ईक्षेण लाक्षारसं देवि त्वं मुरवैरिणः प्रणमने यत्किञ्चिदाकुञ्चया श्रीपादाम्बुजमन्यधास्य शिरसि त्वत्पादलाक्षाञ्छिते श्रीभूम्योरितरप्रणामकृतमित् अन्योन्यमाशङ्कया रोषव्याकुलयोश्चिरं स भगवान् जायेत पर्याकुलः
प्रागुद्वाहविधो हिमाचलसदस् अश्मादिरोहाययन् अस्प्रक्ष्यामि वियुद्धुनीमिति पुनः सत्यं विधातुं च यत् दैत्योक्षेपणसाहसे विरचिते संवाहनार्थं च यत् पादग्रहणत्रयं विजयते शर्वेणि शर्वाणि ते शुम्भस्ते किल देवि रागकलहे पादप्रहारोत्सवं लब्धुं काङ्क्षितवानुपायमिह खल्वग्नो न विज्ञातवान् यद्यायोत्स्यत घोरमाहिषवपुः धारी स वैरी ततः प्राघ्नानिष्यत मूर्ध्नि कोमलरुचा पादारविन्देन ते आनम्रे गिरिशे पदप्रहरणे दत्ते भवत्यारुषा नाथे किं महिषोऽहमित्यभिहिते देवेन तस्मिन् क्षणे आलिश्वकुलितस्मिताशु पुनरुप्युत्थामपुष्यदृशः तन्मौलौ जयति द्वितीयमपि ते पादाब्जसन्ताडनम् पादाग्रं तव सङ्ग्रमश्रमवसाद् अक्षारिलाक्षारसं विन्यस्तं मृगनायकोपरि चिरात् जीयादगेन्द्रात्मजे यत्कान्त्यैव च लोहितो मृगपतिः दैत्याप्रहारोद्गलत् रक्ताम्बः कणिका वहन्नपि तथा नामानि वैमानिकैः नैवालिम्पनिलिम्पमूर्धसुनवा सिंहोपरित्यज्यतां मा चेदं महिषस्य मूर्ध्निरभसात् आलिप्य लोलुप्यतां पत्न्युर्मौळिनदीजले परमिदं संक्षालनीयं त्वयेत् आलीकेलिगिरो जयन्ति गिरिजे त्वत्पादलाक्षार्पणे न त्वैव प्रथमं त्वदङ्घ्रिकमलं तौ पुष्पं वनन्तावुभौ त्रैलोक्यं महसाभिभूय चरतो व्योमान्तरप्रान्तरे नाधेतौ कथमन्यथा परिगळत् लाक्षारसाक्षालितौ वीक्ष्येते भृशशोनिबिम्बमुदयारम्भे प्रियां भावुकौ त्रैलोक्यं वशयन्ति पापपटलिम् उच्चाटयन्त्युच्चकैः विद्वेषं जनयन्त्यधर्मविषये प्रस्ताम्भयस्त्यापदम् आकर्ष्यन्ति विवाञ्छितानि महिषस्वर्वैरिणो मारणाः चित्रं त्वत्पदसिद्धचोन्ननिवहाः षट्कर्मणां साधकाः किं कल्पद्रुमपञ्चकं प्रणमताम् आकाङ्क्षितापादने किं पञ्चायुधबाणपञ्चकमिदं मारारिसम्मोहने सूक्ष्मं किञ्चन पञ्चभूतवपुषो विश्वस्य किं कारणं त्वत्पादाङ्गुलिपञ्चकात्मकमिदं किं भाति शम्भुः प्रिये डोलाकेलिषु दूरदूरगमने प्रेङ्को घनविभ्रमे मेदिन्यामनिपातितं जयति ते नाधे पदाम्भोरुहं भक्त्या सन्नमतां त्वदाननगलत् गानामृतामूर्च्छया भूपृष्ठे चिरसायिनां दिविशदाम् आघट्टनासाद्वसात् मञ्जीरप्रसरन्मसारसुषमारूपा कलिन्दात्मजा त्वच्छच्छायनखांशु सञ्चयमयी गङ्गा च सङ्गामुका शोणः पादरुचां च यश्च मिलितो यत्रित्वदङ्ग्रे ततो भजन्तीव पदन्ति तत्र मुनयः सर्वेऽपि सर्वाङ्गणे मञ्जीरार्पितशक्रनीलशकलश्रीचञ्चली काञ्चितं राजद्रेणुविभूषितं परमहम् आलीभिरासेवितं त्वत्पादाग्रसरोजमङ्गुलिदलच्छायाभिराभासुरं विश्वक्षोभिनकांशुजालपयसि स्वच्छे समुच्छोभते मञ्जीरस्वरमञ्जुविष्किररवे तत्सङ्गिनीलोपलच्छायारूपतमोलवेन कमिषात् अक्षीणतारागणे सन्ध्यारागनिभस्वकान्तिपटले त्वत्पादमूलात्मका
प्रत्यूषोपगमे हि देवि लभते लोकः प्रबोधोदयम् विद्यामुक्तिरमावधूषु नितरां कामातुरा मानवाः तप्तास्त्वन्नखकान्तिचन्दनरसैरालिप्य गात्रं निजं त्वत्पादाम्बुरुचिप्रवालनिचिते भूमितले शेरते नित्यं देवि भवत्कृपा प्रियसखी विश्वासतः केवलम् जीरक्वणितैः क्षिपन्निव मुहुः श्रीमन्नखांशुद्गमैः दैत्येन्द्रं प्रहसन्निवारुणरुचा रुष्यन्निवास्मै भृशं धीरायां त्वयि निर्विकारमनसि त्वत्पादयेवास्फुटं पुष्णन् वैरिविकारमेष महिषध्वंसी परित्रायताम् विप्रं देवि शिरस्पन्दने माहिषं पिष्ट्वा ततोऽधः पदं चित्सन्त्यां त्वयि कण्ठभञ्जनभिया कण्ठीरवे विद्रुते मेधिन्यामपि भीतकम्पिततनौ प्रेमत्वराशालिना सर्वेणैव निजाङ्कसीं निहितं पादद्वयं ते जयेत् पूर्वं देवि पदाम्बुजेन महिषप्रध्वांसनाभ्यासतः पश्चात् कुत्सितशुम्भदैत्यविजयो व्येयं कृतः किं त्वया नो चेत् भाति कथं कुसुम्भविजयी पादाग्रदेशोऽयमित् आलापे गिरिशस्य तद्विविजयते मन्दस्मितं देवि ते बिभ्राणे मनोज्ञयावकरसं मञ्जुध्वनिन्नूपुरश्लेषालङ्कृतिशालिना नखमणि जातप्रसादश्रिया एकेनैव पदेन देवि महिषध्वंसे महीयस्तरः श्लोकोऽयं रचितस्त्वयेति विबुधाः संश्लाघनं कुर्वते त्वं शम्भोर्महिषी भवस्य गसुते तेनोपहासायते दैत्योऽयं महिषी भवन्नुपगतः सोऽयं कथं क्षम्यते इत्थं नूपुरनिस्वनैरिव वदन् पादस्त्वदीयोरुषा शस्रत्प्रग्रहणात् पुरैव महिषं पिशन् परित्रायताम् दिव्यपङ्कशयोऽद्य कोऽपि महिषच्छद्मामहन् कण्टकः पादेनाहत इत्युधूढहसितं सख्या समावेदिते सद्यः कण्टकशालिना करतलेनासाद्य पादाम्बुजम् गृह्णन्नार्तिविनोदनाय गिरिशो जीयात्प्रियस्ते शिवे त्वत्पादाङ्गुलिपल्लवैरगसुते देवि स्वयं पञ्चभिः पञ्चत्वं गमितो महासुर इति स्वात्मानुरूपं कृतम् एतैरेव नतो जनश्रिदशतां नीतो महेशः पुनः लक्षत्वं गमितः प्रसूनधनुषो विस्मापनं त्वद्वयं ब्राह्मं माघवनं च वाहनमहो मन्दैर्घतैर्निन्दितं धावल्येन नखत्विषां विहसितो वाहोऽपि माहेश्वरः इत्थं वाहनवैरितां भजति ते पादस्ततो मन्महे कात्यायन्यमुनान्यघानि महिषः कार्तान्तवाहभ्रमात् सीमन्तप्रकरे सुरेन्द्रसुदृशां सिन्दूररेखात्मना माणिक्यद्युतिसंज्ञयैव मुकुटी कोटिषु दैत्यद्रुहं शम्भोर्मूर्ध्नि जटाघटारुणरुचि व्याजेन पादप्रभैः वैकाते परिणाममेति करुणामूर्ते गिरीन्द्रात्मजे नो केशः परिमाश्रयस्सु मनसां पादाब्जरेणुश्च ते नो मन्दारसिता परं स्मितरुचिः मञ्जीरयोश्च द्वयी नो बाहुः कलहं समेत्य जयति त्वद्यानलीलाप्यसौ नो शुम्भत्तरलाक्षमाननमिदं पादाम्बुजं चाम्बिके नाथे तावकवाह सिंहचलिताः पादमूलेन ता नूनं बभ्रमुरभ्रमुप्रियमुखा दिक्कुम्भिवीराश्चिरं
नो चेदेश कथं तदुन्नतशिरः सिन्दूरसन्दोहजो रागस्ते चरणाम्बुजे परिणमन् अद्यापि विद्योतते त्वत्पादोऽयमजाश्रितश्च रुचिरस्पर्शान्वितो योगिनाम् अन्तःस्थाकृतिरुष्मभाक् च महिषा प्रध्वंसनः प्रक्रमे एवं खल्वखिलाक्षरात्मकममुं शैलेन्द्रकन्ये कथं भाषन्ते न तवर्गबन्धुमपवर्गालम्बनं वा जनाः उन्मीलन्नकमण्डलैः मकणः शोणप्रभागैरिकं बिभ्राणः परिशोभमानकटको भूयो वनैकाश्रयः गायत्सिद्धवधूनिषेविततलः पादस्त्वदीयः शिवे राजत्येष हिमाद्रिपादवधितं युक्तं हिमाद्रेः सुते दिक्पालैर्दशभिः पृथक् पृथगयं त्वत्पादयोरर्पितो दृश्यो भक्त्यनुराग एव दशधा शोणाङ्गुलिश्रीमिषात् पादाभ्यामपि तान् प्रति प्रकटिता नूनं प्रसादाङ्कुरा दृश्यन्ते नखकान्तिपङ्क्तिदशका व्याजेन शैलात्मजे मेघानां कुलुषस्य चाप्रतिहता दारः क्रमन्तां चिरं नो दृश्येन्मददानवारिविभवो नाकस्य नागस्य च पुत्रोऽयं मम सैनिकाश्च दधतां नित्यं जनन्तः सुखं त्वत्पादाम्बुजपातिनः सुरपतेः इत्थं जयन्त्यर्थनाः आज्यासक्तकरैर्द्विजन्मभिरहं हूयेयनो दानवैः स्वाहा रोचितमस्तु पार्श्वमनिशं तादृक् च हव्यं लभे रक्षावानिति भूतिमानिति च मे शब्दप्रसिद्ध्या शिवे नोपेक्षोऽहमिति त्वदङ्घ्रिनमने जीयासुरग्निर्गिरः तद्भक्ताघमबुद्धिपूर्वलिखितं स्याच्चेक्षमेधः शिवे कान्तस्ते मयि रोषवान् कुरु पुनः तस्यार्द्रभावं शनैः देवि त्वं महिषाभिहन्त्रिचकितं त्रायस्वमेवाहनं कालस्येति जयन्ति ते पदनतौ लोलस्य सम्प्रार्थनाः धर्माचारपरोऽहमित्यवमतो रक्षोभिरेकान्वयैः मह्यं देवि विनिन्दिता दशमधुः जातिद्विषश्चामराः दैवातिद्युभयच्युतो विशरणो रक्षोऽहमित्यादयः त्वत्पादप्रणतौ जयन्ति निवृतेः अत्याकुलः प्रार्थनाः त्वत्पुत्र्या मम वा मुकुन्द गृहता भाग्यं न संक्षीयतां माहं पायिषि कुम्भजेन मुनिना कल्पन्तसूर्येण वा द्वेधा मे सुरवाहिनी दयितता साधु त्वया रक्ष्यतां त्वत्पादाम्बुजपातिनो जलपतेः चित्तं जयन्त्यर्थनाः विश्वप्राणमयी त्वमेव मम तु प्राहुर्जगत्प्राणतां सर्वस्यापि सदा गतिर्हि भवति मामेव माहुर्जनाः लज्जापादकमीदृशं जननिनः किं कुर्महे पाहि माम् इत्येवं पवनस्य ते पदनतौ वाचो जयन्त्याकुलाः शङ्खोल्लासिगलोज्ज्वले समकरे पद्मेन कुन्दस्मिते पादाग्राधृतकच्छपे मुखमहापद्मे मुकुन्दाश्रिते इत्यस्मन्निधिगात्रिनीलनयने चर्चात्मिके पाहि माम् इत्थं पादनतिः शिवे विजयते सख्युः कुबेरस्य ते सन्नामेषु भवत्पदाम्बुजनखच्चायां जटासङ्गिनीं गङ्गेत्यालिजना वदन्ति वितथं मा भूर्मुधा कोपिनी दृष्टिं मय्यपनीयतां परुषमप्येकं वचो दीयताम् ईशानस्य भवानि ते पदनतां वित्तं जयन्त्यर्थनाः
नाभीतो भवमादितस्तव बलात् पाश्चादभीतोऽस्महं त्र्यक्षेण त्रिमुखीकृतोऽपि चतुरस्योऽहं तवैव स्तवैः त्वं विश्वात्मतयोपजन्यन पुनः स्रष्टारमाख्याहि माम् इत्थं देवि जयन्ति ते पदनतो वाणीपतेर्वाणयः आशीरस्ति मुखे विडम्बयति मां भूयोऽपि चाशि स्पृहा भोगः सन्धिसहस्रदा पुनरहं भोगान् कथं प्रार्थये शेषोऽहं स्पृहयाम्यशेषसुखमित्येतच्चाहासास्पदं नाथे चिन्तय सर्वमित्यहि पतेः त्वत्पादपातो जयेत् पार्वत्याः पदमत्र दृश्यमिति वा पादे भवत्वेन वा साधुत्वात् तदुपास्तये हिततया पाधान्यमो निस्फुटम् सैषा मुक्तिपुरी गिरीन्द्रतनया भक्तेन नारायणेन आबद्धा खलु सप्ततिर्दिशतु वः कल्याणहल्लोहलम् శ్రీ నారాయణ భట్టతిరి విరచితం శ్రీపాద సప్తతి సంపూర్ణం. శ్రీ నారాయణ భట్టతిరి వారు నారాయణం రచించిన తర్వాత రోగ విముక్తుడై శ్రీ గురువాయూరప్పన్ సేవలో తరిస్తూ ఉన్నప్పుడు శ్రీ నారాయణ భట్టతిరి వారికి శ్రీకృష్ణులు వారు కలలో కనిపించి అతనిని ఉత్తర కేరళలో ఉన్న మూకోళ భగవతి దేవి ఆలయానికి వెళ్ళమని ఆజ్ఞాపించినట్లు ఆయన ఆదేశానుసారం నారాయణ భట్టతిరి వారు అమ్మవారిని ఆరాధించడానికి ముక్కోల వచ్చినట్లు చెప్తారు. గురువాయూరు నుండి ముక్కోతలకు 25 కిలోమీటర్లు. శ్రీ నారాయణ భట్టతిరి వారు ఇక్కడ వారి జీవితం గడిపే కాలంలో ఆ భగవతి యొక్క పాద పద్మాలపైన 70 శ్లోకాలు రచించి అమ్మవారి పాదాలకు అంకితమిచ్చి ముక్తి పొందారు కాబట్టి అది ముక్తి స్థలం అని కూడా ప్రతీతి. నారాయణం రచించి వ్యాధి నివారణ చేసుకున్న తర్వాత ముక్తిని కూడా పొందాలని దేవి మీద 70 శ్లోకాలు రచించి ముక్తిని పొందారు శ్రీ నారాయణ భట్టతిరి వారు. ఎంతో విశిష్టమైనవి ఈ శ్లోకాలు. జై కామాక్షి. ఓం శ్రీమాత్రే నమః.